श्रीसूर्यमाहात्म्यं यस्योदयास्तसमये शिवाद्या अपि चाञ्जलिं वदनन्ति विश्वसाक्षी स प्रत्यक्षः श्रूयते रविः। यदधीना कालगतिर्यद धीनाः क्रियाः समाः यन्मन्त्रेण द्विजत्वाप्तिर्यन्मन्त्रेण कृतार्थतां लौकिक्यपि व्यवहृतिर्यत्प्रसादात् प्रवर्तते स्मर्यते स्माद्विश्वसृष्टिः सवितुः श्रूयतेऽपि च। जगतस्तस्थुषश्चात्मा सूर्यस्तं बहुधा जगुः मूर्तामूर्तं जगत सर्वं प्राणापानात्मकं श्रुतं प्राणः सूर्यो परश्चन्द्रस्तयोः सर्वं प्रतिष्ठितं श्रीसूर्यकिरणावेशात् चन्द्रस्यापि च चन्द्रता अतश्चन्द्रो न भिन्नोऽस्मात् स सूर्यः सकलात्मकः यं विना जगदान्ध्यं हि स देवः कैर्न पूज्यते तमोमुं ग्रसतीत्येषां दृष्टवादो न तात्विकः तस्माद्भक्तेष्टदो देवो वरोर्कश्चापराजितः। यस्योदयास्तसमये शिवाद्या अपि चाञ्जलिं वदनन्ति विश्वसाक्षी स प्रत्यक्षः श्रूयते रविः। यदधीना कालगतिर्यद धीनाः क्रियाः समाः यन्मन्त्रेण द्विजत्वाप्तिर्यन्मन्त्रेण कृतार्थतां लौकिक्यपि व्यवहृतिर्यत्प्रसादात् प्रवर्तते स्मर्यते स्माद्विश्वसृष्टिः सवितुः श्रूयतेऽपि च। जगतस्तस्थुषश्चात्मा सूर्यस्तं बहुधा जगुः मूर्तामूर्तं जगत सर्वं प्राणापानात्मकं श्रुतं प्राणः सूर्यो परश्चन्द्रस्तयोः सर्वं प्रतिष्ठितं श्रीसूर्यकिरणावेशात् चन्द्रस्यापि च चन्द्रता अतश्चन्द्रो न भिन्नोऽस्मात् स सूर्यः सकलात्मकः यं विना जगदान्ध्यं हि स देवः कैर्न पूज्यते तमोमुं ग्रसतीत्येषां दृष्टवादो न तात्विकः तस्माद्भक्तेष्टदो देवो वरोर्कश्चापराजितः। यस्योदयास्तसमये शिवाद्या अपि चाञ्जलिं वदनन्ति विश्वसाक्षी स प्रत्यक्षः श्रूयते रविः। यदधीना कालगतिर्यद धीनाः क्रियाः समाः यन्मन्त्रेण द्विजत्वाप्तिर्यन्मन्त्रेण कृतार्थतां लौकिक्यपि व्यवहृतिर्यत्प्रसादात् प्रवर्तते स्मर्यते स्माद्विश्वसृष्टिः सवितुः श्रूयतेऽपि च। जगतस्तस्थुषश्चात्मा सूर्यस्तं बहुधा जगुः मूर्तामूर्तं जगत सर्वं प्राणापानात्मकं श्रुतं प्राणः सूर्यो परश्चन्द्रस्तयोः सर्वं प्रतिष्ठितं श्रीसूर्यकिरणावेशात् चन्द्रस्यापि च चन्द्रता अतश्चन्द्रो न भिन्नोऽस्मात् स सूर्यः सकलात्मकः यं विना जगदान्ध्यं हि स देवः कैर्न पूज्यते तमोमुं ग्रसतीत्येषां दृष्टवादो न तात्विकः तस्माद्भक्तेष्टदो देवो वरोर्कश्चापराजितः। यस्योदयास्तसमये शिवाद्या अपि चाञ्जलिं वदनन्ति विश्वसाक्षी स प्रत्यक्षः श्रूयते रविः। यदधीना कालगतिर्यद धीनाः क्रियाः समाः यन्मन्त्रेण द्विजत्वाप्तिर्यन्मन्त्रेण कृतार्थतां लौकिक्यपि व्यवहृतिर्यत्प्रसादात् प्रवर्तते स्मर्यते स्माद्विश्वसृष्टिः सवितुः श्रूयतेऽपि च। जगतस्तस्थुषश्चात्मा सूर्यस्तं बहुधा जगुः
मूर्तामूर्तं जगत् सर्वं प्राणापानात्मकं श्रुतं प्राणः सूर्यो परश्चन्द्रस्तयोः सर्वं प्रतिष्ठितं श्रीसूर्यकिरणावेशात् चन्द्रस्यापि च चन्द्रता अतश्चन्द्रो न भिन्नोऽस्मात् स सूर्यः सकलात्मकः यं विना जगदान्ध्यं हि सदेवः कैर्न पूज्यते तमोमुं ग्रसतीत्येषां दृष्टवादो न तात्विकः तस्माद् भक्तेष्टदो देवो वरोर्कश्चापराजितः यस्योदयास्तसमये शिवाद्या अपि चाञ्जलिं वदनन्ति विश्वसाक्षी स प्रत्यक्षः श्रूयते रविः यदधीना कालगतिर्यद धीनाः क्रियाः समाः यन्मन्त्रेण द्विजत्वाप्तिर्यन्मन्त्रेण कृतार्थतां लौकिक्यपि व्यवहृतिर्यत्प्रसादात् प्रवर्तते स्मर्यते स्माद्विश्वसृष्टिः सवितुः श्रूयतेऽपि च जगतस्तस्थुषश्चात्मा सूर्यस्तं बहुधा जगुः मूर्तामूर्तं जगत् सर्वं प्राणापानात्मकं श्रुतं प्राणः सूर्यो परश्चन्द्रस्तयोः सर्वं प्रतिष्ठितं श्रीसूर्यकिरणावेशात् चन्द्रस्यापि च चन्द्रता अतश्चन्द्रो न भिन्नोऽस्मात् स सूर्यः सकलात्मकः यं विना जगदान्ध्यं हि सदेवः कैर्न पूज्यते तमोमुं ग्रसतीत्येषां दृष्टवादो न तात्विकः तस्माद् भक्तेष्टदो देवो वरोर्कश्चापराजितः यस्योदयास्तसमये शिवाद्या अपि चाञ्जलिं वदनन्ति विश्वसाक्षी स प्रत्यक्षः श्रूयते रविः यदधीना कालगतिर्यद धीनाः क्रियाः समाः यन्मन्त्रेण द्विजत्वाप्तिर्यन्मन्त्रेण कृतार्थतां लौकिक्यपि व्यवहृतिर्यत्प्रसादात् प्रवर्तते स्मर्यते स्माद्विश्वसृष्टिः सवितुः श्रूयतेऽपि च जगतस्तस्थुषश्चात्मा सूर्यस्तं बहुधा जगुः मूर्तामूर्तं जगत् सर्वं प्राणापानात्मकं श्रुतं प्राणः सूर्यो परश्चन्द्रस्तयोः सर्वं प्रतिष्ठितं श्रीसूर्यकिरणावेशात् चन्द्रस्यापि च चन्द्रता अतश्चन्द्रो न भिन्नोऽस्मात् स सूर्यः सकलात्मकः यं विना जगदान्ध्यं हि सदेवः कैर्न पूज्यते तमोमुं ग्रसतीत्येषां दृष्टवादो न तात्विकः तस्माद् भक्तेष्टदो देवो वरोर्कश्चापराजितः यस्योदयास्तसमये शिवाद्या अपि चाञ्जलिं वदनन्ति विश्वसाक्षी स प्रत्यक्षः श्रूयते रविः यदधीना कालगतिर्यद धीनाः क्रियाः समाः यन्मन्त्रेण द्विजत्वाप्तिर्यन्मन्त्रेण कृतार्थतां लौकिक्यपि व्यवहृतिर्यत्प्रसादात् प्रवर्तते स्मर्यते स्माद्विश्वसृष्टिः सवितुः श्रूयतेऽपि च जगतस्तस्थुषश्चात्मा सूर्यस्तं बहुधा जगुः मूर्तामूर्तं जगत् सर्वं प्राणापानात्मकं श्रुतं प्राणः सूर्यो परश्चन्द्रस्तयोः सर्वं प्रतिष्ठितं श्रीसूर्यकिरणावेशात् चन्द्रस्यापि च चन्द्रता अतश्चन्द्रो न भिन्नोऽस्मात् स सूर्यः सकलात्मकः यं विना जगदान्ध्यं हि सदेवः कैर्न पूज्यते तमोमुं ग्रसतीत्येषां दृष्टवादो न तात्विकः तस्माद् भक्तेष्टदो देवो वरोर्कश्चापराजितः
यस्योदयास्तसमये शिवाद्या अपि चाञ्जलिं वदनन्ति विश्वसाक्षी स प्रत्यक्षः श्रूयते रविः यदधीना कालगतिर्यद् धीनाः क्रियाः समाः यन्मन्त्रेण द्विजत्वाप्तिर्यन्मन्त्रेण कृतार्थतां लौकिक्यपि व्यवहृतिर्यत्प्रसादात् प्रवर्तते स्मर्यते स्माद्विश्वसृष्टिः सवितुः श्रूयतेऽपि च जगतस्तस्थुषश्चात्मा सूर्यस्तं बहुधा जगुः मूर्तामूर्तं जगत सर्वं प्राणापानात्मकं श्रुतं प्राणः सूर्यो परश्चन्द्रस्तयोः सर्वं प्रतिष्ठितं श्रीसूर्यकिरणावेशात् चन्द्रस्यापि च चन्द्रता अतश्चन्द्रो न भिन्नोऽस्मात् स सूर्यः सकलात्मकः यं विना जगदान्ध्यं हि सदेवः कैर्न पूज्यते तमोमुं ग्रसतीत्येषां दृष्टवादो न तात्विकः तस्माद् भक्तेष्टदो देवो वरोर्कश्चापराजितः यस्योदयास्तसमये शिवाद्या अपि चाञ्जलिं वदनन्ति विश्वसाक्षी स प्रत्यक्षः श्रूयते रविः यदधीना कालगतिर्यद् धीनाः क्रियाः समाः यन्मन्त्रेण द्विजत्वाप्तिर्यन्मन्त्रेण कृतार्थतां लौकिक्यपि व्यवहृतिर्यत्प्रसादात् प्रवर्तते स्मर्यते स्माद्विश्वसृष्टिः सवितुः श्रूयतेऽपि च जगतस्तस्थुषश्चात्मा सूर्यस्तं बहुधा जगुः मूर्तामूर्तं जगत सर्वं प्राणापानात्मकं श्रुतं प्राणः सूर्यो परश्चन्द्रस्तयोः सर्वं प्रतिष्ठितं श्रीसूर्यकिरणावेशात् चन्द्रस्यापि च चन्द्रता अतश्चन्द्रो न भिन्नोऽस्मात् स सूर्यः सकलात्मकः यं विना जगदान्ध्यं हि सदेवः कैर्न पूज्यते तमोमुं ग्रसतीत्येषां दृष्टवादो न तात्विकः तस्माद् भक्तेष्टदो देवो वरोर्कश्चापराजितः यस्योदयास्तसमये शिवाद्या अपि चाञ्जलिं वदनन्ति विश्वसाक्षी स प्रत्यक्षः श्रूयते रविः यदधीना कालगतिर्यद् धीनाः क्रियाः समाः यन्मन्त्रेण द्विजत्वाप्तिर्यन्मन्त्रेण कृतार्थतां लौकिक्यपि व्यवहृतिर्यत्प्रसादात् प्रवर्तते स्मर्यते स्माद्विश्वसृष्टिः सवितुः श्रूयतेऽपि च जगतस्तस्थुषश्चात्मा सूर्यस्तं बहुधा जगुः मूर्तामूर्तं जगत सर्वं प्राणापानात्मकं श्रुतं प्राणः सूर्यो परश्चन्द्रस्तयोः सर्वं प्रतिष्ठितं श्रीसूर्यकिरणावेशात् चन्द्रस्यापि च चन्द्रता अतश्चन्द्रो न भिन्नोऽस्मात् स सूर्यः सकलात्मकः यं विना जगदान्ध्यं हि सदेवः कैर्न पूज्यते तमोमुं ग्रसतीत्येषां दृष्टवादो न तात्विकः तस्माद् भक्तेष्टदो देवो वरोर्कश्चापराजितः यस्योदयास्तसमये शिवाद्या अपि चाञ्जलिं वदनन्ति विश्वसाक्षी स प्रत्यक्षः श्रूयते रविः यदधीना कालगतिर्यद् धीनाः क्रियाः समाः यन्मन्त्रेण द्विजत्वाप्तिर्यन्मन्त्रेण कृतार्थतां लौकिक्यपि व्यवहृतिर्यत्प्रसादात् प्रवर्तते स्मर्यते स्माद्विश्वसृष्टिः सवितुः श्रूयतेऽपि च जगतस्तस्थुषश्चात्मा सूर्यस्तं बहुधा जगुः मूर्तामूर्तं जगत सर्वं
प्राणापानात्मकं श्रुतं प्राणः सूर्यो परश्चन्द्रस्तयोः सर्वं प्रतिष्ठितं श्रीसूर्यकिरणावेशात् चन्द्रस्यापि च चन्द्रता अतश्चन्द्रो न भिन्नोऽस्मात् स सूर्यः सकलात्मकः यं विना जगदान्ध्यं हि स देवः कैर्न पूज्यते तमोमुं ग्रसतीत्येष दृष्टवादो न तात्विकः तस्माद्भक्तेष्टदो देवो वरोर्कश्चापराजितः यस्योदयास्तसमये शिवाद्या अपि चाञ्जलिं वदनन्ति विश्वसाक्षी स प्रत्यक्षः श्रूयते रविः यदधीना कालगतिर्यद धीनाः क्रियाः समाः यनमन्त्रेण द्विजत्वाप्तिर्यनमन्त्रेण कृतार्थतां लौकिक्यपि व्यवहृतिर्यत्प्रसादात् प्रवर्तते स्मर्यते स्माद्विश्वसृष्टिः सवितुः श्रूयतेऽपि च जगतस्तस्थुषश्चात्मा सूर्यस्तं बहुधा जगुः मूर्तामूर्तं जगत सर्वं प्राणापानात्मकं श्रुतं प्राणः सूर्यो परश्चन्द्रस्तयोः सर्वं प्रतिष्ठितं श्रीसूर्यकिरणावेशात् चन्द्रस्यापि च चन्द्रता अतश्चन्द्रो न भिन्नोऽस्मात् स सूर्यः सकलात्मकः यं विना जगदान्ध्यं हि स देवः कैर्न पूज्यते तमोमुं ग्रसतीत्येष दृष्टवादो न तात्विकः तस्माद्भक्तेष्टदो देवो वरोर्कश्चापराजितः यस्योदयास्तसमये शिवाद्या अपि चाञ्जलिं वदनन्ति विश्वसाक्षी स प्रत्यक्षः श्रूयते रविः यदधीना कालगतिर्यद धीनाः क्रियाः समाः यनमन्त्रेण द्विजत्वाप्तिर्यनमन्त्रेण कृतार्थतां लौकिक्यपि व्यवहृतिर्यत्प्रसादात् प्रवर्तते स्मर्यते स्माद्विश्वसृष्टिः सवितुः श्रूयतेऽपि च जगतस्तस्थुषश्चात्मा सूर्यस्तं बहुधा जगुः मूर्तामूर्तं जगत सर्वं प्राणापानात्मकं श्रुतं प्राणः सूर्यो परश्चन्द्रस्तयोः सर्वं प्रतिष्ठितं श्रीसूर्यकिरणावेशात् चन्द्रस्यापि च चन्द्रता अतश्चन्द्रो न भिन्नोऽस्मात् स सूर्यः सकलात्मकः यं विना जगदान्ध्यं हि स देवः कैर्न पूज्यते तमोमुं ग्रसतीत्येष दृष्टवादो न तात्विकः तस्माद्भक्तेष्टदो देवो वरोर्कश्चापराजितः यस्योदयास्तसमये शिवाद्या अपि चाञ्जलिं वदनन्ति विश्वसाक्षी स प्रत्यक्षः श्रूयते रविः यदधीना कालगतिर्यद धीनाः क्रियाः समाः यनमन्त्रेण द्विजत्वाप्तिर्यनमन्त्रेण कृतार्थतां लौकिक्यपि व्यवहृतिर्यत्प्रसादात् प्रवर्तते स्मर्यते स्माद्विश्वसृष्टिः सवितुः श्रूयतेऽपि च जगतस्तस्थुषश्चात्मा सूर्यस्तं बहुधा जगुः मूर्तामूर्तं जगत सर्वं प्राणापानात्मकं श्रुतं प्राणः सूर्यो परश्चन्द्रस्तयोः सर्वं प्रतिष्ठितं श्रीसूर्यकिरणावेशात् चन्द्रस्यापि च चन्द्रता अतश्चन्द्रो न भिन्नोऽस्मात् स सूर्यः सकलात्मकः यं विना जगदान्ध्यं हि स देवः कैर्न पूज्यते तमोमुं ग्रसतीत्येष दृष्टवादो न तात्विकः तस्माद्भक्तेष्टदो देवो वरोर्कश्चापराजितः यस्योदयास्तसमये शिवाद्या अपि चाञ्जलिं
वदनन्ति विश्वसाक्षी स प्रत्यक्षः श्रूयते रविः यदधीना कालगतिर्यद धीनाः क्रियाः समाः यन्मन्त्रेण द्विजत्वाप्तिर् यन्मन्त्रेण कृतार्थतां लौकिक्यपि व्यवहृतिर् यत्प्रसादात् प्रवर्तते स्मर्यते स्माद्विश्वसृष्टिः सवितुः श्रूयतेऽपि च जगतस्तस्थुषश्चात्मा सूर्यस्तं बहुधा जगुः मूर्तामूर्तं जगत् सर्वं प्राणापानात्मकं श्रुतं प्राणः सूर्यो परश्चन्द्रस्तयोः सर्वं प्रतिष्ठितं श्रीसूर्यकिरणावेशात् चन्द्रस्यापि च चन्द्रता अतश्चन्द्रो न भिन्नोऽस्मात् स सूर्यः सकलात्मकः यं विना जगदान्ध्यं हि स देवः कैर्न पूज्यते तमोमुं ग्रसतीत्येषां दृष्टवादो न तात्विकः तस्माद् भक्तेष्टदो देवो वरोर्कश्चापराजितः यस्योदयास्तसमये शिवाद्या अपि चाञ्जलिं वदनन्ति विश्वसाक्षी स प्रत्यक्षः श्रूयते रविः यदधीना कालगतिर्यद धीनाः क्रियाः समाः यन्मन्त्रेण द्विजत्वाप्तिर् यन्मन्त्रेण कृतार्थतां लौकिक्यपि व्यवहृतिर् यत्प्रसादात् प्रवर्तते स्मर्यते स्माद्विश्वसृष्टिः सवितुः श्रूयतेऽपि च जगतस्तस्थुषश्चात्मा सूर्यस्तं बहुधा जगुः मूर्तामूर्तं जगत् सर्वं प्राणापानात्मकं श्रुतं प्राणः सूर्यो परश्चन्द्रस्तयोः सर्वं प्रतिष्ठितं श्रीसूर्यकिरणावेशात् चन्द्रस्यापि च चन्द्रता अतश्चन्द्रो न भिन्नोऽस्मात् स सूर्यः सकलात्मकः यं विना जगदान्ध्यं हि स देवः कैर्न पूज्यते तमोमुं ग्रसतीत्येषां दृष्टवादो न तात्विकः तस्माद् भक्तेष्टदो देवो वरोर्कश्चापराजितः यस्योदयास्तसमये शिवाद्या अपि चाञ्जलिं वदनन्ति विश्वसाक्षी स प्रत्यक्षः श्रूयते रविः यदधीना कालगतिर्यद धीनाः क्रियाः समाः यन्मन्त्रेण द्विजत्वाप्तिर् यन्मन्त्रेण कृतार्थतां लौकिक्यपि व्यवहृतिर् यत्प्रसादात् प्रवर्तते स्मर्यते स्माद्विश्वसृष्टिः सवितुः श्रूयतेऽपि च जगतस्तस्थुषश्चात्मा सूर्यस्तं बहुधा जगुः मूर्तामूर्तं जगत् सर्वं प्राणापानात्मकं श्रुतं प्राणः सूर्यो परश्चन्द्रस्तयोः सर्वं प्रतिष्ठितं श्रीसूर्यकिरणावेशात् चन्द्रस्यापि च चन्द्रता अतश्चन्द्रो न भिन्नोऽस्मात् स सूर्यः सकलात्मकः यं विना जगदान्ध्यं हि स देवः कैर्न पूज्यते तमोमुं ग्रसतीत्येषां दृष्टवादो न तात्विकः तस्माद् भक्तेष्टदो देवो वरोर्कश्चापराजितः यस्योदयास्तसमये शिवाद्या अपि चाञ्जलिं वदनन्ति विश्वसाक्षी स प्रत्यक्षः श्रूयते रविः यदधीना कालगतिर्यद धीनाः क्रियाः समाः यन्मन्त्रेण द्विजत्वाप्तिर् यन्मन्त्रेण कृतार्थतां लौकिक्यपि व्यवहृतिर् यत्प्रसादात् प्रवर्तते स्मर्यते स्माद्विश्वसृष्टिः सवितुः श्रूयतेऽपि च जगतस्तस्थुषश्चात्मा सूर्यस्तं बहुधा जगुः मूर्तामूर्तं जगत् सर्वं प्राणापानात्मकं श्रुतं प्राणः सूर्यो परश्चन्द्रस्तयोः
स्तयोः सर्वं प्रतिष्ठितं श्रीसूर्यकिरणावेशात् चन्द्रस्यापि च चन्द्रता अतश्चन्द्रो न भिन्नोऽस्मात् स सूर्यः सकलात्मकः यं विना जगदान्ध्यं हि स देवः कैर्न पूज्यते तमोमुं ग्रसतीत्येषां दृष्टवादो न तात्विकः तस्माद् भक्तेष्टदो देवो वरोर्कश्चापराजितः यस्योदयास्तसमये शिवाद्या अपि चाञ्जलिं वदनन्ति विश्वसाक्षी स प्रत्यक्षः श्रूयते रविः यदधीना कालगतिर्यद धीनाः क्रियाः समाः यन्मन्त्रेण द्विजत्वाप्तिर्यन्मन्त्रेण कृतार्थतां लौकिक्यपि व्यवहृतिर्यत्प्रसादात् प्रवर्तते स्मर्यते स्माद्विश्वसृष्टिः सवितुः श्रूयतेऽपि च जगतस्तस्थुषश्चात्मा सूर्यस्तं बहुधा जगुः मूर्तामूर्तं जगत् सर्वं प्राणापानात्मकं श्रुतं प्राणः सूर्यो परश्चन्द्रस्तयोः सर्वं प्रतिष्ठितं श्रीसूर्यकिरणावेशात् चन्द्रस्यापि च चन्द्रता अतश्चन्द्रो न भिन्नोऽस्मात् स सूर्यः सकलात्मकः यं विना जगदान्ध्यं हि स देवः कैर्न पूज्यते तमोमुं ग्रसतीत्येषां दृष्टवादो न तात्विकः तस्माद् भक्तेष्टदो देवो वरोर्कश्चापराजितः यस्योदयास्तसमये शिवाद्या अपि चाञ्जलिं वदनन्ति विश्वसाक्षी स प्रत्यक्षः श्रूयते रविः यदधीना कालगतिर्यद धीनाः क्रियाः समाः यन्मन्त्रेण द्विजत्वाप्तिर्यन्मन्त्रेण कृतार्थतां लौकिक्यपि व्यवहृतिर्यत्प्रसादात् प्रवर्तते स्मर्यते स्माद्विश्वसृष्टिः सवितुः श्रूयतेऽपि च जगतस्तस्थुषश्चात्मा सूर्यस्तं बहुधा जगुः मूर्तामूर्तं जगत् सर्वं प्राणापानात्मकं श्रुतं प्राणः सूर्यो परश्चन्द्रस्तयोः सर्वं प्रतिष्ठितं श्रीसूर्यकिरणावेशात् चन्द्रस्यापि च चन्द्रता अतश्चन्द्रो न भिन्नोऽस्मात् स सूर्यः सकलात्मकः यं विना जगदान्ध्यं हि स देवः कैर्न पूज्यते तमोमुं ग्रसतीत्येषां दृष्टवादो न तात्विकः तस्माद् भक्तेष्टदो देवो वरोर्कश्चापराजितः यस्योदयास्तसमये शिवाद्या अपि चाञ्जलिं वदनन्ति विश्वसाक्षी स प्रत्यक्षः श्रूयते रविः यदधीना कालगतिर्यद धीनाः क्रियाः समाः यन्मन्त्रेण द्विजत्वाप्तिर्यन्मन्त्रेण कृतार्थतां लौकिक्यपि व्यवहृतिर्यत्प्रसादात् प्रवर्तते स्मर्यते स्माद्विश्वसृष्टिः सवितुः श्रूयतेऽपि च जगतस्तस्थुषश्चात्मा सूर्यस्तं बहुधा जगुः मूर्तामूर्तं जगत् सर्वं प्राणापानात्मकं श्रुतं प्राणः सूर्यो परश्चन्द्रस्तयोः सर्वं प्रतिष्ठितं श्रीसूर्यकिरणावेशात् चन्द्रस्यापि च चन्द्रता अतश्चन्द्रो न भिन्नोऽस्मात् स सूर्यः सकलात्मकः यं विना जगदान्ध्यं हि स देवः कैर्न पूज्यते तमोमुं ग्रसतीत्येषां दृष्टवादो न तात्विकः तस्माद् भक्तेष्टदो देवो वरोर्कश्चापराजितः